श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 81तमः सर्गः। भार्गवशापः। समुहूर्तादुपश्रुत्य देवर्षिः अमितप्रभः स्वमाश्रमं शिष्यवृतः क्षुधार्तः सन्न्यवर्तत। सोपश्यत् अरजां दीनां रजसा समभिप्लुतां ज्योत्स्नामिवारुणग्रस्तां प्रत्यूषेण विराजति। तस्य रोषः समभवत् क्षुधार्तस्य विशेषतः निर्दहन्निव लोकां स्त्रीन् शिष्यांश्चैतदुवाचः। पश्यध्वं विपरीतस्य दण्डस्याविजितात्मनः विपत्तिं घोरसङ्काशां क्रुद्धाम् अग्निशिखामिव। क्षयोऽस्य दुर्मतेः प्राप्तः सानुगस्य दुरात्मनः यः प्रदीप्तां हुताशस्य शिखां वै स्प्रष्टुमिच्छति। यस्मात् स कृतवान् पापं ईदृशं घोरसंहितं तस्मात् प्राप्स्यति दुर्मेधाः फलं पापस्य कर्मणः। सप्तरात्रेण राजासौ सभृत्य बलवाहनः पापकर्मसमाचारः वधं प्राप्स्यति दुर्मतिः। समन्ताद्योजनशतं विषयं चास्य दुर्मतेः धक्ष्यते पांशुवर्षेण महता पाकशासनः। सर्वसत्त्वानि यानीह स्थावराणि चराणि च महता पांशुवर्षेण विलयं सर्वतोगमन्। दण्डस्य विषयो यावत् तावत् सर्वसमुच्छ्रयं पांशुवर्षमिवालक्ष्यं सप्तरात्रं भविष्यति। इत्युक्त्वा क्रोधतां राक्षः तदाश्रमनिवासिनं जनं जनपदान्तेषु स्थीयतामिति चाब्रवीत्। श्रुत्वा तु शनसो वाक्यं सोऽश्रमावसथो जनः निष्क्रान्तो विषयात् तस्मात् स्थानं चक्रेथ बाह्यतः। स तथोक्त्वा मुनिजनम् अरजामिदमब्रवीत् इहैव वस दुर्मेधे आश्रमे सुसमाहिता। इदं योजनपर्यन्तं सरहासुरुचिरप्रभम् अरजे विज्वरा भुङ्क्ष्व कालश्चात्र प्रतीक्ष्यताम्। त्वत्समीपे च ये सत्त्वाः वासमेष्यन्ति तां निशाम् अवध्याः पांशुवर्षेण ते भविष्यन्ति नित्यदा। श्रुत्वा नियोगं ब्रह्मर्षेः सारजा भार्गवी तदा तथेति पितरं प्राह भार्गवं भृशदुःखिता। इत्युक्त्वा भार्गवो वासम् अन्यत्र समकारयत्। तच्च राज्यं नरेन्द्रस्य
सभृत्य बलवाहनं सप्ताहात् भस्मसाद्भूतं यथोक्तं ब्रह्मवादिना। तस्यासौ दण्डविषयः विन्ध्यशैवलयोः नृप शप्तो ब्रह्मर्षिणा तेन वैधर्म्ये सहिते कृते। ततः प्रभृति काकुत्स्था दण्डकारण्यमुच्यते तपस्विनः स्थिताः यत्र जनस्थानमतोऽभवत्। एतत् ते सर्वमाख्यातं यन्मां पृच्छसि राघव सन्ध्याम् उपासितुं वीर समयो ह्यति वर्तते। एते महर्षयः सर्वे पूर्णकुम्भाः समन्ततः कृतोदका नरव्याघ्र आदित्यं पर्युपासते। स तैः ब्राह्मणमभ्यस्तं सहितैर्ब्रह्मवित्तमैः रविरस्तं गतो राम गच्छोदकमुपस्पृश। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 81तमः सर्गः।